దకారాది శ్రీ దత్త సహస్రనామ స్తోత్రం. ఓం దత్తాత్రేయో దయాపూర్ణో దత్తో దత్తక ధర్మకృత్ దత్తాభయో దత్తధైర్యో దత్తారామోదరార్ధనః దవో దవగ్నో దకదో దకపో దకదాధిపః దకవాసీ దకధరో దకసాయి దకప్రియః దత్తాత్మా దత్తసర్వస్వో దత్తభద్రో దయాగణః దర్పకో దర్పకరుచిర్దర్పకాతిశయాకృతిః దర్పకీ దర్పక కళాభిఘ్నో దర్పకపూజితః దర్పకో నో దర్పకోక్షవేగ హృద్దర్పకార్దనః దర్పకాక్షీడ్ దర్పకాక్షీ పూజితో దర్పకాదిభూః దర్పకో పరమో దర్పమాలి దర్పకః దర్పః దర్పదో దర్పత్యాగి దర్పాతిగోదమీ దర్భదృగ్దర్భకృద్దర్భీ దర్భస్థో దర్భపీఠగః ధనుప్రియో ధనుస్తుత్యో ధనుజాత్మజమోహహృత్ ధనుజఘ్నో ధనుజజిద్దనుజ శ్రీవిభంజనః దమో దమీడ్ దమకరో దమివంద్యో దమిప్రియః దమాదియోగవిద్ధమ్యో దమ్యలీలో దమాత్మకః దమాధీదమసంపన్నలభ్యో దమనపూజితః దమదో దమసంభావ్యో దమమూలో దమీష్టదః దమితో దమితాక్షస్య దమితేంద్రియవల్లభః దమూనా దమూనాభస్య దమదేవో దమాలయః దయాకరో దయామూలో దయావస్యో దయావ్రతః దయావాన్ దయనీయేశో దయితో దయితప్రియః దయనీయానసూయ భూర్దయనీయాతినందనః దయనీయ ప్రియకరో దయాత్మా చ దయానిధిః దయార్ద్రో దయితాశ్వతో దయాశ్లిష్టో దయాగణః దయావిష్టో దయాభీష్టో దయాప్తో దయనీయదృక్ దయావృతో దయాపూర్ణో దయాయుక్తాంతరస్థితః దయాళుర్దయనీయేక్షో దయాసింధుర్దయోదయః దరద్రావితవాతస్య దరద్రావితభాస్కరః దరద్రావితవహ్నిస్య దరద్రావితవాసవః దరద్రావితమృత్యుశ్చ దరద్రావితచంద్రమాః దరద్రావితభూతోగో దరద్రావితదైవతః దరాస్రదృగ్దర్దరో దరాక్షో దరహేతుకః దరదూరో దరాతీతో దరమూలో దరప్రియః దరవాజ్యో దరదవో దరదృగ్దరవల్లభః దక్షిణావర్తదరపో దరో దస్నానతత్పరః దరప్రియో దస్రవంద్యో దశ్రేష్టో దస్రదైవతః దరకంఠో దరాభస్య దరహంతా దరానుగః దరరావద్రావితారిర్దరరావార్దితాసురః దరరావమహామంత్రో దరరావార్పితధీర్ధరీట్
दरदृग्दरवासी च दरसायी दरासनः दरकृद्दरहृच्चापि दरगर्भोदरातिगः दरिद्रपो दरिद्री च दरिद्रजनसेवदिः दरीचरो दरीसंस्थो दरीक्रीडो दरीप्रियः दरीलभ्यो दरीदेवो दरीकेतनहृत्स्थितिः दरातिहृद्दलनकृद्दलप्रीतिर्दलोदरः दलादर्शनुग्राही च दलादनसुपूजितः दलादगीतमहिमा दलादलहरिप्रियः दलासनो दलचतुष्टयचक्रगतो दली द्वित्र्यस्रपद्मगतिविद्दसहस्राजीवभेदकः द्विषड्डलाब्जभेदा च द्व्यष्टास्राब्जविभेदकः द्विदलस्थो दशशतपत्रपद्मगतिप्रदः द्व्यक्षरावृत्ति कृद्वक्षो दशास्य वरदर्पः दवप्रियो दवचरो दवसायी दवालयः दवीयां दववक्त्रश्च दविष्टायनपारकृत् दवमाली दवदवो दवदोषनिशातनः दवसाक्षी दवत्राणो दवारामो दवस्तगः दशहेतुर्दशातीतो दशाधारो दशाकृतिः दशषड्वं दसंविद्धो दशषड्वन्दभेदनः दशाप्रदो दशाभिघ्नो दशासाक्षी दशाहरः दशायुधो दशमहाविद्यार्च्यो दशपञ्चदृक् दशलक्षणलक्ष्यात्मा दशषड्वाक्यलक्षितः ददुर्व्रातविहितध्वनिज्ञापितवृष्टिकः दशपालो दशबलो दशेन्द्रियविहारकृत् दशेन्द्रियगणाध्यक्षो दशेन्द्रियदृगूर्ध्वगः दशैकगुणगम्यश्च दशेन्द्रियमलापः दशेन्द्रियप्रेरकश्च दशेन्द्रियनिबोधनः दशैकमाममेयश्च दशैकगुणचालकः दशभूदर्शनाभिघ्नो दर्शनादर्शितात्मकः दशाश्वमेधतीर्देष्टो दशास्य रथचालकः दशास्य गर्वहर्ता च दशास्य पुरभञ्जनः दशास्य कुलविध्वंसी दशास्यानुभूजितः दर्शनप्रीतिदो दर्शयजनो दर्शनादरः दर्शनीयो दशबलपक्षभिच्च दशार्तिः दशातिगो दशाशापो दशग्रन्थविशारदः दशप्राणविहारी च दशप्राणगतिर्दृशिः दशाङ्गुलाधिकात्मा च दासार्हो दशषट्सुभुक् दशप्रागाद्यङ्गुलीककरनम्रद्विडन्तकः दशब्राह्मणभेदघ्नो दशब्राह्मणभेदकृत् दशब्राह्मणसम्पूज्यो दशनार्तिनिवारणः दोषाग्नो दोषदो दोषाधिपबन्धुर्द्विषद्धरः दोषैकदृक्पक्षघाती दष्ट सर्पातिशामकः दधिक्राश दधिक्रामो
चक्रावगामी दध्यज्मुनिष्टदः दधि प्रियो दधि स्नातो दधिपो दधि सिन्धुगः दधिभो दधिलिप्ताङ्गो दध्यक्षतविभूषणः दधिद्रप्सप्रियो दभ्रवेज्यविज्ञातविग्रहः दहनो दहनाधारो दहरो दहरालयः दह्रदृग्दहाराकाशो दहराच्छादनान्तकः दग्धभ्रमो दग्धकामो दग्धार्ति दग्धमत्सरः दग्धभेदो दग्धमदो दग्धार्तिर्दग्धवासनः दग्धारिष्टो दग्धकष्टो दग्धार्तिर्दग्धदुष्क्रियः दग्धासुरपुरो दग्धभुवनो दग्धसत्क्रियः दक्षो दक्षाद्वरदं ध्वंसी दक्षपो दक्षपूजितः दाक्षिणात्यार्चितपदो दाक्षिणात्यसुभावगः दक्षिणासो दक्षिणेशो दक्षिणासादिताध्वरः दक्षिणार्पितसल्लोको दक्षवामादिवर्जितः दक्षिणोत्तरमार्गज्ञो दक्षिण्यो दक्षिणार्हकः द्रुमाश्रयो द्रुमावासो द्रुमासायी द्रुमप्रियः द्रुमजन्मप्रदो दृष्टो द्रुरूपभवसातनः द्रुमत्वगम्बरो द्रोणो द्रोणीस्थो द्रोणपूजितः दृगणी दृद्यणास्त्रस्य दृशिष्यो दृधर्मदृक् द्रविणार्धो द्रविणदो द्रावणो द्राविडप्रियः द्रावितप्राणताघो द्राक्फलो द्राक्षेन्द्रमार्गवित् द्रागीयायुर्दधानो द्रागीयान् द्राक्प्रसादकृत् धृततोषो धृतगतिव्यतीतो धृतभोजनः दृफलासी दृदला भुग्दृशद्वत्या प्लवादरः द्रुपदेड्यो धृतमतिर्धृतीकरणकोविदः धृतप्रमोदो धृतिदृग्धृतिक्रीडा विचक्षणः दृढो दृढाकृतिर्दार्ढ्यो दृढसत्त्वो दृढव्रतः दृढच्युतो दृढबलो दृढार्थासक्तिधारणः दृढभक्ति दृग्दृढभक्तिवरप्रदः दृढभक्तिज्ञो दृढभक्तो दृढाश्रयः दृढदण्डो दृढयमो दृढप्रदो दृढाङ्गकृत् दृढकायो दृढध्यानो दृढाभ्यासो दृढासनः दृग्धो दृग्दोषहरणो दृष्टिद्वन्द्वविराजितः दृक्पूर्वो दृग्जन्मो अतीतो दृक्पूतगमनो दृगीत् दृगिष्टो दृष्ट्यविषमो दृष्टिहेतुर्दृष्टनुः दृग्लभ्यो दृक्त्रयमुतो दृग्बाहुल्यविराजितः द्युपतिर्द्युपदृग्द्युस्तो द्युमणि द्युप्रवर्तकः द्युदेहो द्युगमो द्युस्तो द्युभूर्द्युर्द्युर्लयो द्युमान् द्युनिर्गति द्युति द्यूनस्थानदोषहरो द्युभुक् द्यूतकृद्यूतहृद्यूतदोषहृद्यूतदूरगः दृप्तो दृप्तार्धनो द्योस्तो द्योपालो द्योनिवासकृत्
द्राविताल्पमृत्युर्द्रावितरैतवः द्यावा भूमिसन्धिदर्शी द्यावा भूमिधरो द्युदृक् द्योतकृद्योतहृद्योति द्योताक्षो द्योतदीपनः द्योतमूलो द्योतितात्मा द्योतौ द्योतिताखिलः द्वयवादिमतद्वेषी द्वयवादिमतान्तकः द्वयवादिजयी दीक्षा द्वयवादिनिवृन्तनः द्वष्टवर्षवया द्वष्टनृपवन्ध्यो द्विषट्क्रियः द्विषत्कलानिधि द्विभिचर्म दृग्द्वष्टजातिकृत् द्वष्टोपचारदयितो द्वष्टसर्वतनुर्द्विभित् द्वक्षराख्यो द्वष्टकोटिस्वजपीष्टार्धपूरकः द्विपाद्वात्मा द्विगुर्द्विषो द्व्यतीतो दिव्यप्रकाशकः द्वैतीभूतात्मको द्वैतीभूतचिद्वैदशामकः द्विसप्तभुवनाधारो द्विसप्तभुवनेश्वरः द्विसप्तभुवनान्तस्थो द्विसप्तभुवनात्मकः द्विसप्तलोककर्ता द्विसप्तलोकाधिपो द्विषः द्विसप्तविद्याभिज्ञो द्विसप्तविद्याप्रकाशकः द्विसप्तविद्याविभवो द्विसप्तेन्द्रपदप्रदः द्विसप्तमनुमान्यश्च द्विसप्तमनुपूजितः द्विसप्तमनुदेवो द्विसप्तमन्वन्तरा द्विकृत् द्विचत्वारिंशदुद्धता द्विचत्वारि कलास्तुतः द्विस्तनीगोरसा स्पृग्विहाय नीपालको द्विभुक् द्विसृष्टिर्द्विविदो वीर्यो द्विपदो द्विजधर्मकृत् द्विजो द्विजातिमानस्य द्विजदेवो द्विजातिकृत् द्विजप्रेष्ठो द्विजश्रेष्ठो द्विजराजसुभूषणः द्विजराजाग्रजो द्विजान सुभोजनः द्विजास्यो द्विजभक्तो द्विजातभृद्विजसत्कृतः द्विविधो द्व्यावृत्तिर्द्वन्द्ववारणो द्विमुखाधनः द्विजपालो द्विजगुरुर्द्विजराजासनो द्विपात् द्विजिह्वसूत्रो द्विजिह्वफणछत्रो द्विजिह्वभृत् द्वादशात्मा द्वापरदृग्द्वादशादित्यरूपकः द्वादशीसो द्वादशारचक्रदृग्द्वादशाक्षरः द्वादशीपारणो द्वादश्चर्यो द्वादशषड्बलः द्वासप्ततिसहस्राङ्गनाडीगतिविचक्षणः द्वन्द्वन्दो द्वन्द्वन्दो द्वन्द्वबीभत्सो द्वन्द्वतापनः द्वन्द्वातिहृद्वन्द्वसहोदया द्वन्द्वातिगो द्विगः द्वारदो द्वारविद्वारस्थो द्वारदृग्द्वारिकाप्रियः द्वारकृद्वारगो द्वारनिर्गमक्रम मुक्तिदः द्वारभृद्वारानवकगतिसंस्कृतिक दर्शकः द्वैमातुरो द्वैतहीनो द्वैतारण्यविनोदनः द्वैतास्पृग्द्वैतगो द्वैताद्वैतमार्गविशारदः दाता दातृप्रियो दावो दारुणो दारदाशनः दानदो दारुवसतिर्दास्यज्ञो दाससेवितः दानप्रियो दानतोषो दानज्ञो दानविग्रहः दास्यप्रियो दासपालो दास्यदो दासतोषणः
दावोष्ण हृद्दान्तसेव्यो दान्तघ्नो दान्तवल्लभः धातुदोषो दातकेशो दावचारी च दावपः दायकृद्दाय भुग्दारस्वीकारविधिदर्शकः दारमान्यो दारहीनो दारमेधिसुपूजितः दानवान् दानवारातिर्दानवाभिजनान्तकः दामोदरो दामकरो दारस्नेहात्तचेतनः दर्वीलेपो दारमोहो दारिकाकौतुकान्वितः दारिकादोद्धारकश्च धातुदारुकसारथिः दाहकृद्दाह शान्तिघ्नो दाक्षायण्यादिदैवतः द्राम्बीजो द्रामनुदान्तशान्तो परतवीक्षितः दिव्यकृद्दिव्यविदिव्यो दिविजार्दतः दिक्पो दिक्पतिपो दिगन्तरालुटदृश्यः दिग्दर्शनकरो दिष्टो दिष्टात्मा दिष्टभावनः दृष्टो दृष्टान्तरो दृष्टातिगो दृष्टान्तवर्जितः दिष्टं दिष्टपरिच्छेदहीनो दिष्टनियामकः दिष्टास्पृष्टगतिर्दिष्टे दिष्टकृद्दिष्टचालकः दिष्टदाता दिष्टहन्ता दुर्दिष्टफलसामकः दिष्टव्याप्तजगद्दिष्टसंसको दिष्टयत्नवान् दितिप्रियो दितिस्तुत्यो दितिपूज्यो दितीष्टदः दितिपाखण्डधावो दिग्दिनचर्यापरायणः दिगम्बरो दिव्यकान्तिर्दिव्यगन्धोऽपि दिव्यभुक् दिव्यभावो दिविकृद्दोषहृद्दीप्तलोचनः दीर्घजीवी दीर्घदृष्टिर्दीर्घाङ्गो दीर्घबाहुकः दीर्घश्रवा दीर्घगतिर्दीर्घवक्षाश्च दीर्घपात् दीनसेव्यो दीनबन्धुर्दीनपो दीपितान्तरः दीनोद्धर्ता दीपकान्तिर्दीप्रक्षुरसमायनः दिव्यदीक्षितसम्पूज्यो दीक्षादो दीक्षितोत्तमः दीक्षणीयेष्टिकृद्दीक्षा अदीक्षाद्वयविचक्षणः दीक्षासी दीक्षितान्नासी दीक्षाकृद्दीक्षितादरः दीक्षिताद्यो दीक्षिताद्यो दीक्षिताभीष्टपूर्वकः दीक्षापटुर्दीक्षितात्मा दीक्षितगर्वहृत् दुष्कर्मः दुष्कृतज्ञो दुष्कृतिपावनः दुष्कृत्साक्षी दुष्कृतहृद्दुष्कृद्धा दुष्कृदार्तिदः दुष्क्रियान्तो दुष्करकृद्दुष्क्रियागनिवारकः दुष्कुलत्याजको दुष्कृत्पावनो दुष्कुलान्तकः दुष्कुलाशुहरो दुष्कृद्गतिदो दुष्करक्रियः दुष्कलङ्कविनाशी दुष्कोपो दुष्कण्टकार्दनः दुष्कारी दुष्करतपा दुःखदो दुःखहेतुकः दुःखत्रयहरो दुःखत्रयदो दुःखदः दुःखत्रयातिविद्धुकिपूजितो दुःखशामकः दुःखहीनो दुःखहीनभक्तो दुःखविशोधनः दुःखकृद्दुःखदमनो दुःखितारिषद दुःखनुत् दुःखातिगो दुःखलः दुःखेटार्तिनिवारणः दुःखेट दृष्टिदोषज्ञो दुःखगारिष्टनाशकः दुःखेचरदशातिघ्नो दुष्टकेटानुकूल्यकृत् दुःखोदर्काच्छादको दुःखोदर्कगतिसूचकः
दुःखोदर्कार्धसंत्यागी दुःखोदर्कार्धदोषदृक् दुर्गा दुर्गार्तिहृद्दुर्गी दुर्गेशो दुर्गसंस्थितः दुर्गमो दुर्गमगतिर्दुर्गा रामश्च दुर्गभूः दुर्गानवक सम्पूजो दुर्गानवक संस्तुतः दुर्गतिर्दुर्गमार्गो दुर्गमार्दलः दुर्गतिघ्नो दुर्गतिदो दुर्ग्रहो दुर्गहातिहृत् दुर्ग्रहावेश हृद्दुष्टग्रहनिग्रहकारकः दुर्ग्रहोच्चाटको दुष्टग्रहजिद्दुर्गमादरः दुर्दृष्टिबाधाशमनो दुर्दृष्टिभयाः आपकः दुर्गुणो दुर्गुणातीतो दुर्गुणातीतवल्लभः दुर्गन्धनाशो दुर्गातो दुर्घटो दुर्घटक्रियः दुश्चर्यो दुश्चरित्रारिर्दुश्चित्कीर्त्स्य गदान्तकः दुश्चित्ताह्लादको दुश्चिशास्ता दुश्चेष्टशिक्षकः दुश्चिन्ताशमनो दुश्चिद्दुश्चन्द विनिवर्तकः दुर्जयो दुर्जरो दुर्जिजयी दुर्जेयचित्तजित् दुर्जाप्यहर्ता दुर्वार्ता शान्तिर्दुर्जातिदोषहरित् दुर्जनारिर्दुश्चवनो दुर्जनप्रान्ताहापकः दुर्जनार्तो दुर्जनार्तिहरो दुर्जलदोषहरित् दुर्दीवः दुष्टहन्ता दुष्टार्थपरिपालकः दुष्टविद्रावणो दुष्टमार्गविदुष्टसङ्गहृत् दुर्जीवहत्या संतोषो दुर्जनानकीलनः दुर्जीववैर्हृद्दुष्टोच्चाटको दुस्तरोद्धरः दुष्टदण्डो दुष्टकण्डो दुष्टदृग्दुष्टमुण्डनः दुष्टभावोपशमनो दुष्टविदुष्टशोधनः दुस्तर्कहृद्दुस्तर्कारिर्दुस्ताप परिशान्तिकृत् दुर्दैव हृद्दुर्विघ्नो दुन्दुभ्याघातहर्षकृत् दुर्दिहारो दुर्नय हृद्दुः पक्षिध्वनि दोषहृत् दुष्प्रयोगोपशमनो दुष्प्रतिग्रहदोषहृत् दुर्बलाप्तो दुर्बोधात्मा दुर्बन्धचिद्दुरत्ययः दुर्बाधा हृद्दुर्भय हृद्दुर्बाधोपशमात्मकः दुर्भिक्ष हृद्दुर्यशो हृद्दुरुत्पातोपशामकः दुर्मन्त्रयन्त्रतन्त्र चिद्दुर्मित्रपरितापनः दुर्योग हृद्दुरादर्शो दुराराध्यो दुरासदः दुरत्ययस्वमायाब्धितारको दुरवग्रहः दुर्लभो दुर्लभतमो दुरालापागशामकः दुर्नाम हृदुराचारपावनो दुरपोहनः दुराश्रमाघ हृद्दुर्गपदलब्धचिदात्मकः दुरद्वपारदो दुर्भुक्पावनो दुरितार्तिः दुराश्लेषागहर्ता दुर्मैथुनैनो निबर्हणः दुरामयांतो दुर्वैरहर्ता दुर्व्यसनान्तकृत् दुःसहो दुःशकुन हृद्दुः शीलपरिवर्तनः दुःशोक हृद्दुः शङ्का हृद्दुः सङ्गभयवारणः दुःसहबो दुःसह दृग्दुः स्वप्नभयनाशनः दुःसङ्गदोषसंजात दुर्मनीषा विशोधनः दुःसङ्गिपापदहनो दुःक्षणागनिवर्तनः दुःक्षेत्रपावनो दुःक्षुद्भयहृद्दुः क्षयातिहृत् दुःक्षत्रहृच्च दग्नेयो
दुर्ज्ञानपरिशोधनः दूतो दूतेरको दूतप्रियो दूरस्य दूरदृक् दूनचित्ताह्लादकस्य दूर्वाभो दूष्यपावनः देदीप्यमाननयनो देवो देदीप्यमानवः देदीप्यमानरदनो देश्यो देदीप्यमानदीः देवेष्टो देवगो देवी देवता देवतार्चितः देवमातृप्रियो देवपालको देववर्धकः देवमान्यो देववन्द्यो देवलोकप्रियं वदः देवारिष्टहरो देवाभीष्टदो देवतात्मकः देवभक्तप्रियो देवहोता देवकुलाधृतः देवतन्तुर्देवसंसद्देवद्रोही सुशिक्षकः देवात्मको देवमयो देवपूर्वस्य देवभूः देवमार्गप्रदो देवशिक्षको देवगर्वहृत् देवमार्गान्तरायज्ञो देवयज्ञादिधर्मदृक् देवपक्षी देवसाक्षी देवदेवेश भास्करः देवारातिहरो देवदूतो दैवतदैवतः देवभीतिहरो देवगेयो देवहविर्भुजः देवश्राव्यो देवदृश्यो देवर्णी देवभोग्यभुक् देवीशो देव्यभीष्टार्दो देवीर्जो देव्यभीष्टकृत् देवी प्रियो देवकीजो देशिको देशिकार्चितः देशिकेज्यो देशिकात्मा देवमातृकदेशपः देहकृद्देहदृग्देही देहगो देहभावनः देहपो देहदो देहचतुष्टयविहारकृत् देहीति प्रार्थनीयस्य देहबीजनिकृन्तनः देवनास्पृग्देहनकृद्देहस्पृग्देहभावनः देवदत्तो देवदेवो देहातीतोऽपि देहभृत् देहादेवालयो देहसंगो देहरदेष्टगः देहधर्मा देहकर्मा देहसम्बन्धपालकः देयात्मा देयविद्वेषा परिच्छिन्नस्य देशकृत् देशपो देशवान् देशी देशज्ञो देशिकागमः देशभाषा परिज्ञानी देशभूदेशपावनः देशपूज्यो देवकृतोपसर्गनिवर्तकः दिविषद्विहिता वर्षातिवृष्ट्यादिति सामकः दैवी गायत्रिका जापी दैवसम्पत्तिपालकः दैवी सम्पत्तिसम्पन्नमुक्तिकृद्दैव भावगः दैवसम्पत्तिसम्पन्नछाया स्पृग्दैत्यभावहृत् दैवदो दैवफलदो दैवादित्रिक्रियेश्वरः दैवानुमोदनो दैन्यहरो दैवज्ञदेवतः दैवज्ञो दैववित्पूज्यो दैविको दैन्यकारणः दैन्याञ्जनहृतस्तम्भो दोषत्रयसमप्रदः दोषहर्ता दैवविषग्दोषदो दोर्द्वयान्वितः दोषज्ञो दोहदा शंसी दोग्धा दोषन्ति दोषितः दौरात्म्यधूरो दौरात्म्यः हृद्दौरात्म्यातिशान्तिकृत् दौरात्म्यदोषसंहर्ता दौरात्म्यपरिशोधनः दौर्मनस्य हरो दौत्यकृद्दौत्योपास्तसिक्तिकः दौर्भाग्यदो अपि दौर्भाग्यहृद्दौर्भाग्यातिशान्तिकृत् दौष्ट्यत्र्यो दौष्कुल्य दोषहृद्दौष्कुल्यादिशामकः दम्दसूकपरिष्कारो दम्दसूककृतायुधः दन्तिचर्मपरिधानो दन्तुरो दन्तुरारिहृत् दन्तुरग्नो दण्डधारी दण्डनीतिप्रकाशकः दाम्पत्यार्थप्रदो दम्पत्यच्यो दम्पत्यभीष्टदः
दंपति द्वेषशमनो दंपति प्रीतिवर्धनः दंतो लोकलको दंश्री दंत्यास्यो दंतिपूर्वगः दंबोली वृद्धंबहर्ता दंज विध्वंसवारणः दंद्रम्यमाणशरणो दंत्यश्वरदपत्तिदः दंद्रम्यमाणलोकार्तिकरो दण्डत्रयाश्रितः दण्डपाण्यच्च पद्दण्डी वासुदेवस्तुतोऽवतु इति श्रीमद्दकारादिदत्तनामसहस्रकम् पठतां शृण्वतां वापि परानन्दपदप्रदम् इति श्रीपरमहंसपरिव्राजकाचार्य श्रीवासुदेवानन्द सरस्वती विरचितं दकारादि श्रीदत्तसहस्रनामस्तोत्रम्।